श्री गणेश पंचरत्न स्तोत्रम् मुदाकरात्तं मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विनाशिलोकरक्षकं अनायकैकनायकं विनाशिते दैत्यकं नटासुभासुनाशकं नमामि तं विनायकं नरेतरात्रिभीकरं नवोदितार्कवास्वरं नमस्तुरारिवृद्ध्यं नताधिकापदुज्जरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं नरेधरोधरं वरं वरेव वक्रवक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनादिमादनं चिरन्तनुक्तिभाजनं पुराणि पूर्वनन्दनं सुराणि गर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयामि भूषणं कपोलदानवारणं भजे पुराणवारणं नितन्तकान्तिमन्तकान्तिकात्मज अचिन्त्यरूपमन्तहीनमन्तराय कुरुन्दरं रुदन्तरे निरन्तरं वसन्तमेन योगिना अनेकदन्तमेव तम् अचिन्तयामि सन्ततम्।